अपरिद्युः अधीतमासीत्। तत्र इतर जीवशरीरेभ्यो वैशिष्ट्यं परमेश्वरस्य विशंसितुं श्रुतीनां काचन श्रुतयः अस्य उपोद्बलकत्वेन उदाह्रियन्ते। का च श्रुतयः इति संसारी धर्मरहितत्वेन न चैव संसारी जीव अतैव अप्रकृतानि जरा पापजरा मरणशोकादिरहितानि स्वेच्छा संपादितानि लीलामङ्गलरूपाणि परमेश्वरस्य तत्र लीलामङ्गलरूपणपि रूपमपि भवति सुमङ्गलः उतैनं गोपादृशं यत्र परमेश्वरस्य असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः। परमेश्वरस्य लीलामङ्गलरूपाणि परमेश्वरस्य स्थिरेभिरङ्गैपरूप उग्रह इत्यादिषु स्थिराणि नित्यानि विज्ञायन्ति। अतः परब्रह्मणः परमेश्वरस्य जीवात् वैशेष्यात् न तद्वद शरीरादिगत दोषापत्तिः। अत्र खलु उपक्रमादिलिङ्गैर्विरूपाक्षं ब्रह्म सर्वोत्कृष्टम् उपास्यम् इति युक्तमेव। तथा ही उपक्रमे अणोरणीयान् ये ऋक्संहितायाम् अणोरणीयान् महतो महीयान् इत्यादिना महिमानमीशं महानारायणोपनिषदि इत्यन्तेन सकलजन्तु हृदयगुहावर्तित्वेन स्वप्रसादातिशयवीतं शोकं पुरुषदर्शनविषयत्वेन च महिमा अतिशयवान् ईशः प्रस्तुतः। स्वप्रसादातिशयवीतं पुनः सप्त अत्र स्वप्रसादातिशयवीतं शोकपुरुषदर्शनविषयत्वेन अत्र वीतशोकः विजिगित्सो अपिपासः इत्यादि वीतशोकः अत्र पुरुषस्वप्रसादातिशयवीतं परमेश्वरस्य प्रसादात्मकत्वं सर्वत्र प्रसादः अत्र भवति परमप्रेमास्पदत्वं निरतिशयवर्णीयत्वात् परमप्रेमास्पदत्वं आनन्दरूपत्वं परमेश्वरस्य भवति। तेन शोकः तत्र न भवति, शोकेन अपरामृष्टः। महिमातिशयवान् ईशः प्रस्तुतः। पुनः सप्तप्राणाः प्रभवन्ति तस्मात् इति सप्तप्राण इति महानारायणीये सप्त प्राणान् सप्त सप्त इति मन्त्रे प्राणानां सप्तसङ्ख्या वर्तते इत्यादिना स एव परमशक्तिमान् प्राणादि जगदुपादानत्वेन निरूपितः। ततश्च यो देवानां प्रथमं पुरस्ताद् विश्वादुको रुद्रो महर्षिः हिरण्यगर्भं पश्यत जायमानम् इति विश्वाधिकत्वेन सर्वज्ञत्वेन सकलकार्यप्रथम हिरण्यगर्भजनकत्वेन च निमित्तभूतः परामृष्टः। स एव ततः परेण नाकम् इति पराकाशगुहावर्ती त्यक्तफलकर्मानुष्ठायिनां वेदान्ततात्पर्यवेदिनां यतीनां जितेन्द्रियाणाम् अत्र यति इति पदेन श्रीकण्ठाचार्यः और अनेन अप्पय्यदीक्षितः अपि तत्र चतुर्थाश्रमी एव न भवन्ति। केवलं तत्र संयत इन्द्रियादि किं भवति संयत किं अस्य नाम किं भवति अवहितकरणेन्द्रियसञ्चारवन्तः भवन्ति यतयः अवहितकरणेन्द्रियसञ्चारवन्तः यतयः भवन्ति। केवलाः ये अन्त्याश्रमिणः सन्यासिनः एव न भवन्ति। तत्र अतैव अत्याश्रमस्थ इति लिखितम्। शिवयोगिनः प्रायशः अत्याश्रमिणः अपि मन्यन्ते। अवधूतप्रकृतिकाः भवन्ति। येभ्यः चतुर्थाश्रमिणां यज्ञ उपरि एकवारम् अत्र निराकृतं यत् यतीति पदेन श्रुतिः यतीनामेव तत्र नास्ति कश्चित् उल्लेखः। जितेन्द्रियाणां परामृतात् परिमुच्यन्ति। तत्र परामृतात् अत्रापि मन्ये यतयः अर्थात् अद्वैतवादिनः यतयः भवन्ति सद्यः मुक्ति मनवानः विमुक्तस्य विमुच्यते ब्रह्मैव सन् ब्रह्माप्नोति। तत्र कश्चित् मृत्योः अनन्तरं विदेहकैवल्यं विदेहमुक्तिर्वा न भवति। तो तत् एतेषां मते तु शैवानां मते शैवागमिकानां मते शिवतुल्यः जायते। यः शिवतुल्यः यावत् जीवं स शिवतुल्यः भवति और देहपातानन्तरं स शिव एव भवति।
तो एवं एषु कश्चित् भेदः विमृश्यते। अत एव यतीनाम् इति यतीनां यतयः चतुर्थाश्रमिणः यतयः न भवन्ति इति उपरि प्रतिपादितम् अप्पय्यदीक्षितेन। यतयः हि नाम अवहितकरणेन्द्रियसञ्चारवन्तः यतयः कश्चिदपि स्यात् स यतः। अयतिः श्रद्धयोपेता योगाच्चलितमानसः। यद्गीतासु अपि यतीति पदं केवलम् अन्त्याश्रमिणां कृते एव नास्ति, नो चेत् तत्र न निराग्निर्न चाक्रियः स सन्न्यासी च योगी च न निराग्निर्न चाक्रियः। तत्र यतीति पदस्य अत्र तत्र गौणरीत्या यतिः तत्र रूढी यति अन्त्याश्रमिषु एव रूढी। अत्र केवलं गौणशक्यार्थः गौणार्थः एव अत्र प्रयुज्यते। कस्तत् प्राप्त उपाय इति प्राप्ते दहरं विपापम् इति दहरोपासनम् आरब्धम्। यस्मिन् तस्मिन् यदन्तस्तदुपासितव्यम् इति दहरपुण्डरीके यदवस्तु तदुपास्यम् इति सामान्येन उक्तम्। तत् किमित्याकाङ्क्षायां दहरपुण्डरीके किं वर्तते, यस्य उपासना स्यात् योगिनां हृदये, तत्र हृदयगुहायां योगिनां हृदये यत् संवित् यद्वा साम्ब परमेश्वरः हृदं सत्यं परं ब्रह्म इत्यादिभिः पुरुषं कृष्णपिङ्गलं शक्ति उमा संपृक्तः परमेश्वरः हृदये उपास्यते इति कैवल्योपनिषद श्रुतिश्च एवम् अर्थः वर्तते। तत् किमित्याकाङ्क्षायां यः परः स महेश्वर इति माहेश्वराख्यं तदुपवर्णितम्। तत् किं रूपं हृदं सत्यम् इत्यादिना विरूपाक्षत्वलक्ष्य विरूपाक्षित विषमाक्ष एव विरूपाक्षः। विषमाक्षः विषम संख्या भवति त्र्यक्षः त्र्यम्बकम् इत्यादिना विरूपाक्षत्वलक्षणरूपम् इत्युसंहृतम्। तत्र अवान्तरवाक्यसिद्धौ नारायणः पूर्वाधिकरणन्यायात् उपासकत्वेन अन्वैति इति युक्तम्। उपासकत्वेन अन्वैति इति युक्तम्। तत्र सर्वेषाम् उपासने अधिकारस्य सर्वभावेपि नारायणग्रहणम् अस्याधिकार्यम्। शिवोपास्तो नारायणस्यैव अधिकारः। इतरस्य जीवस्यापि नारायणभावं प्राप्तस्य नारायणसायुज्यं सारूप्यं वा प्राप्तस्य एव शिवस्य स्वात्माभेदेन अभ्युपगमे अधिकारः वर्तते, यस्य कस्यापि नहि। अत्र सर्वेषाम् उपासने अधिकारस्य सद्भावेपि नारायणग्रहणम् अस्याधिकार्थम्। तत्र उपासनाधिकारेपि बहु वर्तते। किं नाम संस्कारपरामर्शात् तदभावात् विलापात् च शुभसदनादरश्रवणात् तत्र उत्सृष्टः अनाश्रमिणः अधिकारः न भवति। उत्सृष्टो नाश्रमी पुनः तो अत्र अधिकारानधिकार यस्य नारायणोपास्तो अधिकारः तस्यैव परमेश्वरस्य स्वात्मा भेदेन अभ्युपगमे अधिकारः इत्येव प्राप्यते। यः शिवः भूत्वा यजेत् विष्णुं विष्णुर्भूत्वा यजेत् शिवम् इत्यादिना विरूपाक्षम् इति उपसंहृतम्। तत्र अवान्तरवाक्यसिद्धो नारायणः पूर्वाधिकरणन्यायात् उपासकत्वेन अनुवेति इति युक्तम्। अत्र सर्वेषाम् उपासने अधिकारस्य सद्भावः सति अपि नारायणग्रहणम् अस्य आधिक्यार्थं नारायणस्यैव अस्य उपासने अधिकारः। यतोहि अंतर्मुखतया अवस्थितः ईश्वरो बहिरुन्मेषः भवति नारायणः, निमेषोऽन्तः भवति सदाशिवः। तो स्वयं निमिषितः अंतर्मुखतया स्थितः नारायण एव शिवः भवति। अत्र सर्वेषाम् उपासने अधिकारस्य सद्भावः इत्यस्य सद्भावेपि अस्यैव अयमेव अर्थः प्रतीयते। तदिहोपास्येन विरूपाक्षेण ब्रह्मणा तदुपासकस्य नारायणस्य भेदभावनया तद्धर्वैः यस्य प्रतिपादनम् उपादानस्य तदात्मना इति समीचीनम्। विरूपाक्षेण ब्रह्मणा तदुपासकस्य
नारायणस्य अभेदभावनया तद्धर्मैः स्वयं एत आत्मानमेवावीत स्वयं किम् आत्मेत्युपासित उपासीत तो अत्र आत्मनि एव आत्मन्येव आत्मन्येव आत्मानमनुपश्येत आत्मानमेवावीत तो तत्र स्वस्य अहङ्ग्रहोपासना तत्र न भवति स्वयम् उपास्योपासकभावः स्वस्मिन् न कल्प्यते स्वसंविदाकारत्वात् आत्मनि स्वसंविदाकारत्वात् स्वपरसंविदाभावात् स्वसंविदः परसंविदः इति भेदः न भवति आत्मनि अतएव स्वयं शिवः स्वात्मानं न उपासते किन्तु ईषद् बहिर्मुखतया सशिक्षोन्मेष सम्पन्नः जगज्जन्मादिहेतुः सन् ईश्वरः स ईश्वरः उपासकः नारायणः उपासकः और परमेश्वरः उपास्यः इत्येव प्राप्यते इत्येव अत्र अस्य राद्धान्तितं शैवागमिकेषु एवं शिवं मणिजी अत्र भवता काचित् उपपत्तिः तु नास्ति विप्रतिपत्ति विप्रतिपत्तिः तु नास्ति नास्ति स्वामीचरण तद्धर्मैरस्य प्रतिपादनम् उपादानस्य तदात्मानम् इति समीच्य अनुपपत्त्यधिकरणम् अस्य वैशेष्यात् इति अनुपपत्त्यधिकरणमस्य नाम एव अनुपपत्तिः इदानीम् अस्य शिवार्कमुनिदीपिका सूत्रं यदि श्रीकण्ठभाष्यम् अवलोक्यते तर्हि सूत्रम् उपस्थितं स्यात् यदि शिवार्कमुनिदीपिका विचार्यते तर्हि भाष्यम् उपस्थितं स्यात् इतः पठ्यताम् ओको हृदयपण्डुरीकावच्छिन्न वर्णिशकारूपं परमात्मना उपासनास्थानम् अल्पम् इति वस्तुस्वभावात् अवगम्यते ये वस्तुतः अर्भकोकत्वात् तस्य पूर्वार्धः ये सूत्रे शङ्का वर्तते उत्तरार्धे सूत्रस्य उत्तरार्धे अस्य परिहारः वर्तते तो परिहारे कृते सति अपि काचन विप्रतिपत्तिः यत्र अवशिष्टा तत्र कथं स्वल्पवन्निष्कान्तरवर्तितया स्वल्पाश्रयत्व अनल्पत्वविपदेशात् अयं व्यापी न परमेश्वरः इति चेत् न तो द्वितीया विप्रतिपत्तिः सम्भोगप्राप्तिः यदि परमेश्वरस्य चराचर चिदचित् प्रपञ्चशरीरत्वं मन्येत तर्हि जीवशरीरादिवत् भोगायतनत्वात् स्थूल परमेश्वरस्य अपि सुख दुःखादि कर्तृत्व भोक्तृत्वादि सुख दुःखादीनां न श्लेषः स्यात् तत् अस्मिन् सूत्रे निराकृतम् सम्भोगप्राप्तिः इति चेत् ये शङ्का अत्र उत्तरार्धे शङ्का इति चेत् न वैशेष्यात् इति उत्तरार्धे समाधानम् इदा पठ्यतां जी उपास्ये पूर्वानुवाकश्रुतेः ईशरुद्रमहादेवमहेश्वरनामभिः अनन्तरवाक्यश्रुतेन विरूपाक्षत्वादिविशिष्टग्रहणेन परं ब्रह्म इति श्रवणेन च अवगम्यमानस्य परमेश्वर भावस्य अविचलत्वात् अल्पस्थानत्वश्रवणम् एव अल्पस्थानतया ध्येयत्वाभिप्रायेण नेतव्यम् अर्वकौकत्वात् इति कथम् उक्तम् अर्वकौकत्वात् परमेश्वरस्य महतो महि अणोरणीयान् महतो महि अणोरणीयान् अत्र अणीयस्त्वमपि न सिद्ध्यति तत्र अग्रे वक्ष्यमाण निवारशूकवत्तन्वी पीता भास्वत् अणुपमा यद्वा अन्यत्र श्रुत्यन्तरे वर्तते बालाग्रशतभागस्य तस्य भागस्य भागशः इति कृत्वा तस्मादपि सूक्ष्मतमः भवति अणीयान् महतो महीयान् सर्वं विश्वप्रपञ्चं यस्मिन्नन्तर्भूतं ततोपि महत्तरं भवति हृदयाकाशः तत् प्रतिप्राणिः मुष्टिपरिमिते हृदयाकाशे तत्समावेशितुं कथं शक्यते इति शङ्काया परिधानार्थम् उच्यते न वैशेष्यात् तत्र घटाकाशमठाकाशयो घटोपाधि मठोपाधि उपाधि प्रहाणे सति आकाशस्य ऐक्यत्वादिवत् हृदयाकाश बाह्याकाश अंतराकाश चित्ताकाश चिदाकाश येषां तत्त्वोपाधि निरासेन एक एव चिदाकाशः अवशिष्यते और तस्य तु
तत्र देशकालवस्तु कलनाया अभावात् न्यूनत्वम् अतिरेकित्वं व्यापकत्वं संकुचितत्वम् इत्यादि तत्र न संगच्छन्ति। यथा अग्रे पठ्यते ननु उत्तरसूत्रेण परमेश्वरस्य शरीरत्व प्रयुक्तदोषिताकरणं क्रियते। पूर्वम् अंतरादित्य विद्याधिकरणे तन्निराकरणं कृतम्। अग्रेपि गुहाधिकरणे ये भूप्राप्तिकरणे अंतरादित्य विद्याधिकरणं स्मर्यते न वा? अनु ये बहु पूर्वमास येषु अंतरादित्ये पुरुषः हिरण्मयः। जी तो तत् अंतरादित्ये हिरण्मयः अपरः आसीत् कप्यासं पुण्डरीकाक्षम् अस्य आपरणखाग्रात् तपति इत्यादिभ्यः आदित्यमण्डलान्तरवर्तीयः पुरुषः स कश्चित् जीवः जीवविशेषः वा परमेश्वरः वा और तस्यैव सर्वलोक किं वदति सर्वलोक लोक ईशित्वम् और यद्वा सर्वलोक ईशित्वम् अपरं किमासीत् सर्वलोक ईशित्वम् पौर्वापर्याणाम् उपरि अधस्तनीयानां लोकानाम् ईशितृत्वम् आसीत् तत् अत्र निराकृतं यत् तत् कश्चित् तस्य यद्यपि तस्य सकललोक ईशित्वम् अपि अभेदेनैव भवति यतो हि परमेश्वरः भिन्नः तत्र हिरण्यगर्भ सूर्यमण्डलान्तरवर्ती हिरण्मयपुरुषः परमेश्वरेण अविनाभावभूतः अत एव परमेश्वरस्य यत् जगज्जन्मादिहेतुत्वं यद्वा परमेश्वरस्य एव यत् सकलजगत् नियामकत्वं तत् तस्यापि भवति स्वातन्त्र्येण न भवति इति उपरि अंतरादित्यविद्याधिकरणे अस्य निराकरणं जातम्। अग्रेपि गुहाधिकरणे गुहाधिकरणे अस्मदादिशरीरानुप्रवेशेन शरीरित्वप्रयुक्ता दोषशङ्का श्रुतिबलेन निराकरिष्यते। भोक्त्रापत्त्यधिकरणे सकलचिदचिच्छरीरकत्वप्रयुक्ता सा लोकदृष्टान्तबलेन निराकरिष्यते। अंतरादित्यविद्याधिकरणे तु वक्ष्यमाणन्यायावष्टम्भेन भाष्यमात्रे तन्निराकरणं कृतम्। न तत्सूत्रारूढमतो नास्य सूत्रस्य वैयर्थ्यम् इत्याशयः संभोगप्राप्तिरिति चेन्न वैशेष्यात्। अतो अस्य त्रिलोचनत्वादिति अतो अस्य त्रिलोचनत्वात् अस्य त्रिलोचनत्वं यद् त्रिलोचनत्वं विरूपाक्षत्वम् एव त्रिलोचनं विश्वरूपं विरूपाक्षं तत्र विरोचनस्य एव विश्वरूपत्वं न विषं विष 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 विश्वरूपं किमासीत् विरूपाक्षत्वम् एव त्रिलोचनतया विरूपाक्षम् तत्र पञ्चापि भवितुं शक्नुवन्ति विषमाक्षम् इति इत्येषः विरूप इति विषमपर्यायः। अग्रे पठ्यते त्रिलोचनतया विरूपाक्षम् नः वै शरीरस्य सतः प्रिया प्रिययोरपहतिरस्ति इति श्रुतेः सशरीरत्वे सुखदुःखादि कर्म वर्जनीयम्। अतः नायम् उपास्यः परमात्मा परमेश्वरः किन्तु लोकपाल रुद्रवत् कश्चन रुद्रविशेष इति अभ्युपगन्तव्यम् इति भावः। लोकपाल रुद्रः किं भवति? ईशानः ईशानदिशायां रुद्रः भवति। इंद्र अग्नि यम निर्दि वरुण वायु सोम कुबेर ईशानः ईशाने रुद्रः मन्यते। तो तद्वत् ये ईशान दिशायां कश्चित् रुद्रः ईशान दिशाया अधिपतिः लोकपालः रुद्रः तस्यैव अत्र अभिप्रायः ये साक्षात् परमेश्वरस्य अत्र अभिप्रायः नास्ति। जी अग्रे पठामि स्वामिचरणः। आमां तदभिप्रायेणैव पूर्वसूत्रनिराकरणीयापि शङ्का सा तत्र ईशमहेश्वरश्रुतिभ्यां तत्समव्याहृततया सर्वदेव प्रथम हिरण्यगर्भ
सृष्टिविषयतया संसार रुद्रावकत्व प्रवृत्ति निमित्तया रुद्रश्रुत्या अग्निमानुवाक श्रुतस्य विग्रहस्य पारमेश्वरत्व प्रसिद्ध्या ब्रह्मश्रुत्या च निराकृता। यह तु परमेश्वरस्य दुःखादि प्रसंगान्नास्ति स्वतो विग्रहः। कदाचित् विरूपाक्षत्वादि विशिष्टेषु रुद्र विशेषाण विग्रहेषु आविर्भावसत्वात् तथा भूत विग्रहत्व व्यपदेशः। अतएव स्थाने संशयितुं विप्रा इति वायुसंहिताध्याये सदाशिवादि विग्रहेषु एव तस्याविर्भाव उक्तः। अतः अत्र कश्चन रुद्र विशेष एव उक्त रूप विग्रहाभिमानी अत्र उपास्यः प्रतिपाद्यते। तत्र कदाचित् परमेश्वरावेश सद्भाव मात्रेणोपचारात् तस्मिन् परमेश्वर नामाधिश्रवणम् इति शंका। परमेश्वरस्य विग्रहवत्वे दोषा प्रसक्तेः। कैवल्योपनिषदादिषु तदीय दिव्य विग्रह प्रसिद्धेः न अत्र तदीय श्रुतिलिंगानां क्लिष्टगत्यान्यत्र उमा सहायं परमेश्वरं विभुम अत्र विग्रहत्वं प्रतिपाद्यते कैवल्यश्रुत्या। तत्र विग्रहत्वं भवति मन्दमध्याह्नं। ये साक्षात् स्वात्मा तद्ब्रह्माहमिति ज्ञात्वा सर्वदुःखैः तद् वर्तते कैवल्योपनिषदि। ये अत्र अनधिकृताः जागृत स्वप्न सुषुप्तादि प्रपंचम यत् प्रकाशते तद्ब्रह्माहमिति ज्ञात्वा तेभ्यः विलक्षणः साक्षी चिन्मात्रोऽहं सदाशिवः इति आत्मनः चिन्मात्रत्वेन आत्मनः अभ्युपगमे ये नाधिकृता तेषां कृते वैकल्पिकेन हृदये विरजं विशोकं तत्र उमासहाय नीलकण्ठं प्रभुम् उमासहायं परमेश्वरं विभुम् इति मूर्तरूपं विग्रह परमेश्वरस्य विग्रहस्य तत्र उपासना विहिता है जी। यह तु परमेश्वरस्य दुःखादि प्रसंगात् नास्ति स्वतो विग्रहः। अत्र शंका अस्मिन् वैशेष्यात् विशेषात् च अस्मिन् विग्रहत्वात् सशरीरत्वे अशरीरं वाव संतं प्रिया प्रिये न स्पृशतः तो भंग्या किं प्राप्यते शरीरत्वे प्रिया प्रिययोः स्पर्शः। कदाचित् विरूपाक्षत्वादि विशिष्टेषु रुद्रविशेषाणां विग्रहेषु आविर्भावसत्वात्। इदानीं यत्र सर्वव्यापकः परमेश्वरः शिवलिङ्गमूर्तिविग्रहादौ आवाहिताः तस्य विग्रहः रूपेण मन्यते। नर्मदा किं वर्तते नर्मदेश्वरादौ बाणचलैतरलिङ्गादौ परमेश्वरस्य विग्रह उपस्थितिर्मन्यते व्याप्तिः मन्यते। तो अत्र विग्रहत्वं शरीरत्वं कदाचित् एवमपि स्यात् यदा यत्र आवाहनादिकं क्रियते ज्योतिर्लिङ्गादौ तत्र एव परमेश्वरस्य विग्रहत्वं स्यात्। अन्यत्र तु सर्वव्यापकत्वम् अर्थात् शरीरादि देहादि अतीतत्वम् एव तत्र स्यात्। एवं स्यात् चेत् अतएव स्थाने संशयितुं विप्राः। स्थाने संशयितुं विप्राः इति न्यायशास्त्रोक्तम् अपि वर्तते। प्रमाण प्रमेय अनन्तरं किं भवति प्रमाण प्रमेय संशय प्रयोजन दृष्टांत सिद्धांतावयव तर्क निर्णयवाद जल्प वितंडा हेत्वाभासस्थल जाति निग्रह स्थानानां तत्त्वज्ञान निःश्रेयसाधिगमः। तत्र स्थाने संशयितुं विप्रा वायुसंहिताग्रे पठ्यते। वायुसंहिताध्याये सदाशिवादि विग्रहेषु एव तस्याविर्भाव इति प्रतिपादनं तद्वत् प्राकृतो विग्रहः अन्यत्र पठ्यते। वायुसंहिताध्याये सदाशिवादि विग्रहेषु एव तस्याविर्भाव उक्तः। अतः अत्र कश्चन रुद्र विशेष एव उक्त रूप विग्रहाभिमानी अत्र उपास्यः प्रतिपाद्यते। तत्र कादाचित् परमेश्वरावेश सद्भाव मात्रेण उपचारात् तस्मिन् परमेश्वर नामादिश्रवणमिति शंका।
परमेश्वरस्य विग्रहवत्वे दोषा प्रसक्तेः दोषा कैवल्योपनिषदादिषु तदीय दिव्य विग्रह प्रसिद्धेः न अत्र तदीय श्रुतिलिंगानां क्लिष्टगत्या अन्यत्र नयनं कार्यम्। वायुसंहितायां सदाशिवादि विग्रहेषु एव तस्याविर्भाव इति प्रतिपादनं तद्वद् प्राकृतो विग्रहः तस्या साधारणो नास्ति इत्येवम् अर्थं न तु विग्रहमात्र निरासार्थम्। तस्याः संहिताया उपक्रम एव अप्राकृतवपुः श्रीमान् लक्ष्यलक्षणवर्जित इत्यादि श्रवणात् तदुत्तरभागे तदसाधारण सांब विग्रह वर्णन दर्शनाच्च इत्येवम् अत्र निराक्रियत इति विशेषः। परमेश्वर विग्रहस्य अप्राकृतत्वेन अस्मदादिशरीरेभ्यो विशेषान् न तद्वत्वेन सुख दुःख दोष प्रसंग इति परिहाराभिप्रायम् आह न इत्यादिना। वैशेष्यं विशेषः पार्थे शय वैशेष्यात् सूत्रार्थे सूत्रस्य उत्तरे भागे इति चेत न वैशेष्यात् अत्र वैशेष्यं किं विशेषः अत्र वैशेष्यं विशेषः एव स्यात् वैशेष्यम् इत्यनेन किं स्वार्थे शय प्रत्ययः वैशेष्यादि इत्यस्मादादिभ्यः परमेश्वरस्य शक्तिविशेषवत् वत्त्वसूपवैलक्षण्यपरत्वेन अर्थान्तरमाह अतः परब्रह्मण इति अग्रे ननु एवम् अस्यादहर विद्यायाः परमेश्वर उपास्य इति निर्णयः अनुपपन्नः। नारायणस्यैव तदुपास्यत्वात् तस्यैव हि नारायणानुवाके भूयान् महिमा वर्णितः न च वाच्यं पूर्वानुवाके तस्मिन्यदन्तः तदुपासितव्यम् इति उपासना विधिः श्रूयते। तत्रैव च उपासना फलं श्रूयते परामृतात् परिमुच्यन्ति सर्व इति। तत्र च उपास्य परस्य यत्पदस्य यो देवानां यद्वेदादौ इति यो देवानां प्रथमं बभूव रुद्रो महर्षिः इति सम्पूर्णं मन्त्रम् जी यद्वेदादौ स्वरप्रोक्तः वेदान्ते च प्रतिष्ठितं तस्य प्रकृतिलीनस्य यः परस्य महेश्वरः पूर्वोत्तर मंत्र प्रयुक्त रुद्रमहेश्वर शब्द निर्दिष्टे परमेश्वरे अयवसानं स्यात् जी अतः उत्पत्तिशिष्टोपास्यान्तरावरुद्धायाम् उपासनायां नारायणस्य उपास्यत्वेन अन्वयासंभवात् परिशेषाद् उपासकत्वेन अन्वयः स्यात् इति। ये उत्पत्तिशिष्ट गुणान्तरावरोधः भवति उत्पत्तिशिष्टः उपास्यत्वं तज्जलान् इति शान्त उपासीत तज्जलान् जकारः उत्पत्तिः लकारः लयः तद्विशिष्ट तत्सृष्ट उपास्य अंतर अवरुद्धायाम् उपासनायां नारायणस्य उपास्यत्वेन अन्वयात् नारायणस्य उपास्यत्वेन अन्वया संभवात् नारायणस्य उपास्यत्वेन अन्वयः तत्र न संभवति तत्परिशेषाद् उपासकत्वेन एव अन्वयः स्यात् तत्परिशेषः किं परमेश्वरस्य नारायणः उपासकः उपास्यत्वं परमेश्वरस्य एव जी उत्पत्तिशिष्ट गुणान्तरावरोधात् सिद्धे असिद्धे उदाहरित पूर्वापरमन्त्रयोरपि नारायण परत्वात् तथा हि यो देवानाम् इत्यादिना हिरण्यगर्भकारणत्वानुवादो नारायणात् ब्रह्मा जायत इत्यादि पूर्ववादानुसारेण नारायण विषय इति रुद्रपदस्य तस्मिन्नेव कथञ्चित् वृत्तिः कल्पनीया यद्वेदादौ इति मन्त्रस्य अयम् अर्थः। प्रणवाद्या मुने वेदा प्रणवे पर्यवस्थिता ये मुने इति सम्बुध्यन्तुं कस्मिंश्चित् पुराणे एवं लिखितम् अस्मदादयस्तु स्रवत्यनोङ्कृतं पूर्वं पुरस्ताच्च विशीर्यते
अस्येव पुराणेषु प्रणवाद्या मुने वेदाः प्रणवे पर्यवस्ति। अतः सर्वत्र ये एक शम् इति केषाञ्चित् द्वैतवादा उक्तवन्तः। क्वचित् पर्यवसाने शम् क्रियते, क्वचित् जी संपद। हाँ वेदाध्ययने प्रणवं पूर्वमुच्चार्य विहारति तदनन्तरं सावित्रीं पठित्वा आदौ वेदाध्ययनम् आरभेत् अन्ते प्रणवः कैश्चित् न कैश्चित् तालिका करस्फोटः क्रियते, जी कैश्चित् करस्फोटः क्रियते, छूटिकादानं क्रियते, कैश्चित् तु प्रणव एव प्रणवे परि गायत्र्या तर्ह्येव अस्माकं शुक्लयजुर्वेदे प्रणवान्ता न उपास्यते। अन्ते च प्रणवं कुर्वन् नासो वृद्धिमवाप्नुयात्। कृष्णयजुर्वेदीयेभ्यस्तु क्रियते। कृष्णयजुर्वेदीयैः गायत्र्यादि जपे अन्ते प्रणवः नियुज्यते। ऋग्वेदीयेभ्यः अपि अन्ते प्रणवः प्रयुज्यते। तत्र शाखा वेद और देशाचार इत्यादि अनुरोधेन प्रणवे पर्यवस्थिताः तत्र अवचनेनैव तत्र एवमपि अस्य व्यवस्था स्यात्। आदौ यः प्रणवः प्रोक्तः तस्य अक्षरत्वात् ततः निर्गच्छति वेदराशिः तस्मिन् च प्रविलीयते। अतः तत्र तस्य असकृदेव उच्चारणम् अपेक्षते। पुनः द्विवारं तस्य उच्चारणं न भवति। नो चेत् पूर्वोच्चारितस्य क्षयिष्णुत्वम् और पूर्व अन्ते उच्चारितस्य किं कर्तृकत्वं तस्य उत्पत्तिः तत्र भविष्यति। तेन प्रणवस्य अक्षरत्वं येति। अक्षर नित्यत्वे बाधाय स्मृतिर्वेदानाम् उत्पत्तिलयस्थानतया तदा आद्यन्तयो प्रतिष्ठितः स्वरः ओंकारः तस्य प्रकृतिर अकारः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः। तत्र पठ्यताम् केवल निगदेन पठ्यताम् अस्माभिः पुरा पठितम्। जी। प्रणवाद्या मुने वेदाः प्रणवे पर्यवस्थिता इति स्मृतेः वेदानाम् उत्पत्तिलयस्थानतया तद् तदाद्यन्तयोः प्रतिष्ठितः स्वरः ओङ्कारः तस्य प्रकृतिरकारः अकारो वै सर्वा वाक् इति अकारस्य सर्ववाक् प्रकृतित्वश्रवणात् तस्मिन् स्वप्रकृतावकारे लीनस्य अकारात्मतां प्राप्तस्य तस्य ओङ्कारस्य यः परो वाच्यः इदं परः तत्पर इत्यादौ वाच्ये परपदप्रयोगदर्शनात् समहेत्परः इत्थं सर्वशब्दजालप्रकृतितया निखिलवाचकोत्कृष्टाकारवाचस्य निखिलवाच्योत्कर्षयुक्त इति औचितिम् इत्यौचितीम् अवलम्ब्य अकारवाच्यस्य सर्वेश्वरत्वप्रतिपादकोऽयं मन्त्रो नारायणपर एव पर्योष्यते। अत एव अग्रे सहस्रशीर्षं देवम् इत्यारभ्य नारायणस्यैव महिमवर्णनं दृश्यते। तस्मादत्र परमेश्वरस्य उपास्यत्वनिर्णयो न युक्त इत्याशङ्कां मनसि निधाय उपक्रमादिभिः तथा निर्णयस्य युक्तत्वम् उपपादयितुम् उपक्रमते अत्र खलु इति। उपक्रमस्य तावद् ईशश्रुत्या परमेश्वरविषयत्वम् उपपादयति उपक्रम इति। अनन्तरसन्दर्भस्यापि तमेव परमेश्वरम् ईशब्देन उपक्रान्तं सर्वनाम्ना परामृश्य प्रवृत्तत्वान् अन्यविषयत्वशङ्कावकाश इत्याह पुनः इति। यो देवानाम् इति मन्त्रस्य तु स्पष्टं परमेश्वरविषयत्वम् आह ततश्चेति। निमित्तीभूतः परामृष्ट इत्यस्य अयम् अभिप्रायः यत् शब्दयोगेन अनुवाद्यतया प्रतीयमानस्यापि हिरण्यगर्भजनयितृत्वस्य नारायणात् ब्रह्मा जायत इति न पुरो वादः। इह अनुद्यमानस्य रुद्रशब्दवाच्य परमेश्वर गत हिरण्यगर्भजनयितृत्वस्य ततः प्राप्त्यभावात् न हि अनुद्यमानार्थप्रापकस्य पुरोवादत्वं कल्पयितुं युक्तम्। तथा सति यद अग्नये अष्टाकपालो एवं विद्वान् साम्नां स्तुवीत इत्यादीनामपि
यत्किंचित् पूर्ववाद कल्पनया तद अनुवादकत्वाभि अभ्युपगमापत्तेः। नारायणे रुद्रपदस्य लक्षणया नारायणात् ब्रह्मा जायत इत्यस्य प्रापकत्वम् उपपद्यत इति चेत् न अन्योन्याश्रयापत्तेः। रुद्र शब्दस्य नारायणे लक्षणसिद्धौ हि तस्य प्रापकत्वोपपत्त्या अस्य तद अनुवादत्वं सिद्ध्यति, सिद्धे च तद अनुवादत्वे लक्षणाकल्पनम् इति। तस्मात् अनुगुणपूर्ववादासंभवे अस्य य एवं विद्वान् साम्ना स्तुवीत इति वत् अनुवादकत्वमेव भवेत्। संभवति च अस्य अनुगुणपूर्ववादः ब्रह्म विष्णु रुद्रेन्द्रास्ते संप्रसूयन्त इत्यादिः। यदि तु द्वयोः हिरण्यगर्भकारणत्वं न संभवेत तदा रुद्रशब्दस्य वा नारायणे लक्षणा कल्प्यते, नारायणशब्दस्य वा परमेश्वरे। संभवति तु द्वयोः अपि तत्कारणत्वं निमित्तोपादानभावेन इति। एतद् अभिप्रायेणैव एतद् अधिकरणारम्भभाष्येऽपि हिरण्यगर्भोपादानस्य इति नारायणो विशेषितः, यो देवानामिति मन्त्रानन्तरम् आम्नातो यस्मात् परं नापरमस्ति किञ्चित् इति मन्त्रः। तस्य शिवविषयत्वं यस्मात् परतरं नास्ति नापरं च परमात्मनः, न ज्वायोऽस्ति न चाणीयो नमस्तस्मै स्वयंभुवे, येनेदमखिलं व्याप्तं यन्मया मूर्तयः स्मृताः, तस्मै शिवाय महते नमः सूक्ष्मान्तरात्मना इति आस्वलायने स्पष्टीकृतम्। तद अनन्तरं न कर्मणा न प्रजया धनेन वेदान्तविज्ञानसुनिश्चितार्था इति मन्त्रद्वयम् आम्नायते। तदवर्णित परमेश्वर प्राप्त्युपाय तद उपासना विध्यकांक्षानुकूलतया परमेश्वर प्राप्तेः महाफलत्व प्रतिपादकम् इति दर्शयति स एव इति। मम ध्वनि श्रूयते समीचरणः? भावां समीक्षते। नाकः सुखैकरूपं परमाकाशात्मकम् उमापतेः आद्यं स्थानम्। तत्परेण तस्योपरि भूमौ या गुहा परमेश्वरस्य दिव्यमन्दिरं तत्र निहितं सन्निहितम् इति प्राप्तेः स्थानम् उक्तं पूर्वमन्त्रे। तस्य स्थानस्य मुक्तप्राप्यत्वम् उत्तरमन्त्रेण विवृतम्। तत्र संन्यासयोगादतयः शुद्धसत्त्वा इत्यस्य विवरणं त्यक्तफलकर्मानुष्ठायिनाम् इति। यति शब्दः अत्र तस्य विच्छेदः एवं भवति, त्यक्तकर्म फल कर्मानुष्ठायिनां न निराग्निर् न चाक्रियः इत्यत्र न तु त्यक्तकर्मफलः। यतोहि अस्य उपासना समुच्चयवादः अस्य उपजीव्यं वर्तते अस्य भाष्यस्य, अत एव अत्र त्यक्तकर्मफलानुष्ठायिनाम् अर्थात् फलाभिसन्धिरहित कर्म कुर्वताम् एव अत्र भवति संन्यासयोगः इति नाम। नो चेत् तत्र शङ्का क्रियते, ससन्न्यासी च योगी च निराग्निर्न चाक्रिया। प्रत्यक्षं सन्न्यासिनः अक्रियाः सन्न्यासिनः क्रियां न कुर्वन्ति, तस्मात् कर्म न कुर्वन्ति यतयः पारदर्शिनः। ससन्न्यासी च योगी च नाश्रितः कर्मफलं कार्यं कर्म करोति यः, ससन्न्यासी च योगी च निराग्निर्न निराग्निर्न चाक्रिया। तर्हि यदि इमे न निराग्नयः ये आत्मनि अग्नीन् समारोप्य प्रव्रजन्ति, ये अक्रियाः नित्यनैमित्तिककामे प्रायश्चित्तादीनां ये विधिपूर्वकं यैः विसर्जनं कृतं, तो तेषु सन्न्यासी इति पदं रूढि भवति। निराग्निर्नचाक्रियः येषां सन्न्यासित्वं योगित्वं कथं निषिध्यते? अत्र उच्यते कर्मफलम् अर्थात् फलाभिसन्धिरहित कर्मानुष्ठान यैः कर्मणां परित्यागः न कृतं, किन्तु फलाभिसन्धिरहित कर्मणाम् अनुष्ठानं यैः क्रियते ते अपि योगिनः भविष्यद्वृत्त्या तेऽपि योगिनः सन्न्यासिनश्च। अत्र त्यक्तकर्मफलानुष्ठायिनां यति शब्दो अत्र न चतुर्थाश्रमपरः। गृहस्थादीनामपि उपासनाधिकारः, गृहस्थादीनाम् उपासनायाम् अधिकारः तत्र आदीनाम् इति पदेन तत्र भवति अनाश्रमिणाम् अधिकारः नास्ति।
संस्कार परामर्शात् तदभावाभिलापात् च ईश्वरस्य ईश्वरोपास्तो हिरण्यगर्भ उद्गीतोपास्ति इत्यादौ ये तत्र संस्कृताः तेषामेव भवति अधिकारः। आदि इति पदेन अत्र गृहस्थादीनां बटूनां ज्ञान वानप्रस्थानां और मुख्यत्वात् यतीनां ब्रह्मविद्यायाः उपास्तो यतीनामेव मुख्यतया अधिकारः। गृहस्थादीनाम् अपि इति समुचितेन येषाम् अधिकारः गौणरीत्या भवति। तर्हि एव श्रीविद्याक्रमे तु गृहस्थानां केवलं स्थितिक्रमे अधिकारः, बटूनां सृष्टिक्रमे अधिकारः, मनस्थानां यतीनां संहारक्रमे अधिकारः, तुरीयातीत अवधूतानाम् अनाख्यभाषाक्रमे अधिकारः। तत्र चतुर्थाश्रमपरः यदि शब्द अस्मिन् प्रसंगे यतयः शुद्धसत्त्वात् ते परान्तकाले परिमुच्यन्ति सर्वे, अत्र यतयः चतुर्थाश्रमिणः यतयः न भवन्ति। ये केचन उपासनाः अवहितकर्णेन्द्रियसञ्चारवन्तः उपासनादौ दीक्षिता ते सर्वे यतयः इति पदेन निर्दिश्यन्ते। किंतु ये निर्जितेन्द्रियग्राम यतिनो यतयश्च ते, अत्र ये केवलं ये उत्प्रेक्षा एव वर्तते। नहि एते सन्ति यस्यङ्गा वेणुभिर्न भवेत्। कस्मिन् वर्तते? सप्तमे अध्याये 11 श्रीमद्भागवतस्य। किं स्वामिचरणः? मौनानिहा निलायामा दण्डावाक्काय चेतसां यस्येते सन्ति एते यस्य अंग वेणुभिर न भवेत्। तो मौन अनिहा निलायामः दण्डावाक्काय चेतसां स भवति त्रिदण्डी, यस्य न भवन्ति स दण्डी न भवति। तो एवं दण्डलक्षणेनैव केवलं तत्र दण्डीः दण्डिनौ दण्डिनः इति केवलं हस्तः एव दण्डिनः न भवन्ति, किन्तु ये निर्जितेन्द्रियग्राम यतया यतिनः ते भवन्ति यतयः। अत्र चतुर्थाश्रमिणां यतित्वम् अत्र नाभिप्रेतम्। अन्त्याश्रमस्थं यद्वा अत्याश्रमस्थम् अन्त्याश्रमस्थम् इत्यस्मिन् भाष्येऽपि ये तत्सर्वं संन्यासम् अग्रहीत्वा ये अवहितकरेन्द्रियसञ्चारवन्तः और निरुद्धचित्तवृत्ताकः तेभ्यः कैवल्योपनिषद्रीत्या परमेश्वरः स्वहृदयादौ उपासितुं शक्यः। तत्र अन्त्याश्रमे प्रविष्टः स्यात् न वा स्यात् इति नास्ति निर्बन्धः। श्रवणम्? जी स्वामिचरणः। अत्र परामृतशब्दः सञ्चुकोपान्तकाले कस्मश्चित् अन्यत्र वर्तते। परामृतशब्दो नित्यमुक्तस्य परमेश्वरस्य वाचकः। परामृतः अत्र विदेहः केषाञ्चित् वदति प्रायशः सर्वेभ्यः देहपादात् ऊर्ध्वं यावत् देहपादः तावत् जीवन्मुक्तः ततः परं विदेहमुक्तः। किन्तु अत्र परामृतशब्दः नित्यमुक्तपरमेश्वरस्य वाचकः, अर्थात् इहापि सद्यो मुक्तिपक्षः एव प्राधान्येन स्वीक्रियते। तस्मात् ल्यब्लोपे पञ्चमी इत्यभिप्रेत्य व्याचष्टे प्राप्यत्वेन क्व गतः शिवमणिजे? प्राप्यत्वेन वर्णितः महेश्वराख्यं तदुपवर्णितम् इति अत्र अयम् आशयः। अग्रे पठ्यताम्। तस्माद् ल्यब्लोपे पंचमी इत्यभिप्रेत्य व्याचष्टे प्राप्यत्वेन वर्णित इति। महेश्वराख्यं तदुपवर्णितम् इति अत्र अयम् आशयः। यद्वेदादौ इति मन्त्रस्य न तावद् उपक्रमानुरोधेन नारायण विषयतया अर्थवर्णनम् ईशरुद्र अमृत श्रुतिभिः तस्य शिवविषयत्वेन व्यवस्थितत्वात् नापि उपसंहारानुरोधेन ऋतं सत्यम् इत्युपसंहारस्यापि विरूपाक्षश्रुत्यादिभिः तथात्वात्।
नापि सहस्रशीर्षं देवम् इत्यादि अग्रिमसन्दर्भा निरोधेन तस्य उपक्रमोपसंहारैकरूप्य अवगतशिवविषयत्वानुरोधेन उत्पत्तिशिष्टोपास्यविरोधेन च परिशेषात् पद्मकोशप्रतीकाशम् इत्यादिलिङ्गात् महाज्ञेयम् इति विशेषणसामर्थ्य सामर्थ्याच्च चोपासकविषय सामर्थ्याच्च उपासकविषयत्वपर्यवसानात् नापि अस्मिन्नेव मन्त्रे विधेयानुरोधेन यः परः स महेश्वर इति विधेयसमर्पकस्य महेश्वरपदस्य श्रुतिस्मृत्यभिधानकोशलो कोशलोकप्रसिद्धिः शिवसाधारणत्वात् नापि अनुवादानुरोधेन अनुवाद्यभागस्य विधान्तरेणापि अर्थोत्प्रेक्षणसम्भवेन अव्यवस्थितार्थत्वात् तथा अनुवाद्यभागः तत्र अनुवाद्यभागस्य अपि तत्र अर्थ उत्प्रेक्षण तत्र सम्भवति। अत एव व्यवस्थित अर्थः व्यवस्थितार्थत्वं तत्र न भवति अनुवादे। तथा हि अग्निमीळे पुरोहितं योनिस्समुद्रो बन्धुः समानं वरम् इत्येषु श्रुतानाम् अकार उकार मकाराणां वेदादिमध्यान्तवर्णत्वप्रसिद्धेः अकारो वेदादौ प्रोक्तः स्वरः स एव तदन्ते प्रतिष्ठितः समानं वरम् इत्यत्र उपान्त्यः ततः परं स्वराभावेन तस्यैव स्वरत्वात् तस्य प्रकृतिलीनस्य प्रकृतिः विष्णुः वासुदेवः परा प्रकृतिरिति श्रवणात् तस्मिन् लीनस्य भावेन अभेदं प्राप्तस्य वाच्यवाचकयोः भेदो नात्यन्तं विद्यते क्वचिद् इति वा युक्तेः तस्य वेदान्त्यभागपाठगमिताभ्यर्हित भावाकारवाच्यस्य प्रकृतिरूपस्य विष्णोः परः प्रधानभूतः प्रकृतिस्त्वं पुमान् रुद्रस्त्वयि त्वद्वीर्यमाहितं त्वन्नाभिपङ्कजा विष्णोः त्वन्नाभिपङ्कजा जातः पञ्चवक्त्रः पितामहः इत्यादिषु विष्णुरूपां प्रकृतिं प्रति पुरुषत्वेन प्रसिद्धः स महेश्वर इति तावन् मन्त्रार्थम् उत्प्रेक्षितुं शक्यते। अथवा अस्य मन्त्रस्य यजुर्वेदपठितत्वात् वेदः अत्र यजुर्वेदः तस्यादौ पठितः स्वर इकारः ईशित्व इति स एव तदन्तेऽपि प्रतिष्ठितः एवं तपति इति प्रकृतिर्लक्ष्मीः तत्र श्रीरभवद्देवी कमलायतलोचने इति उपक्रमस्य मूलप्रकृतिरव्येति इति कौर्मे प्रयोगात् तस्यां वाच्यवाचकभावेन लग्नस्य दीर्घभावं प्राप्तस्य इति यावत् इकारस्य लक्ष्मीवाचकत्वात् तस्य यः परः पंचमी विषये षष्ठी तस्माद्य उत्तरो वर्णः स महेश्वरः उकारवाच्यो महेश्वर इत्युक्तं भवति इति उत्प्रेक्षितुं शक्यते। तस्य प्रकृतिलीनस्य यः परः स महेश्वरः प्रकृतिर्विष्णुः तस्मिन् लीयते लीना भवति का लक्ष्मी इकारः और लीनस्य यः परः तस्याः लक्ष्मीरपि परतरः यः भवति स महेश्वरः। पंचमी विषये षष्ठी तस्माद् य उत्तरो वर्णः स महेश्वरः। पंचमी विषये षष्ठी तस्मात् इत्यस्मिन् पंचमी विभक्तिः षष्ठी अर्थे न षष्ठी विभक्तिः तस्मात् षष्ठी वर्तते पंचमी तस्मात् पंचमी वर्तते। तस्य प्रकृतिलीनस्य यः परः तो अत्र पंचमी विषये षष्ठी तस्य प्रकृतिलीनस्य यः परः ते प्रकृतिलीनस्य अस्मिन् षष्ठी विभक्ति पंचमी अर्थे वर्तते। विभक्ति व्यत्ययेन तस्माद् य उत्तरो वर्णः उकारात् परतरः उकारवाच्यो स महेश्वरः इति उक्तं भवति इति उत्प्रेक्षितुं शक्यते। अर्थात् अकारवाच्यो महेश्वरः अर्थोत्प्रेक्षायां शिव
और प्रणवस्य ही अकारो न प्रकृति ही अकारो वै सर्वावाग इति श्रुतेः ओंकारेण सर्वावाग संदृण्णानि इति यावत् इति अ, इति वस्तावकत्वात् किंतु मात्रा मात्रा प्रतिमात्रा कृत्वा इति त्रावणीय श्रुते उत्तरोत्तरमात्राणां पूर्वमात्रा लयस्थानत्व प्रतिपादनम् अकार उकारे उकार मकारे मकार ओंकारे ओंकारो अहमेवात्मा चिदात्मकः इति पंचीकरणादौ अपि प्रसिद्धम् यावसाने चतुर्थ्यर्धमात्रे च विवदिष्टः प्रणवः सूक्ष्मावस्थारूपेण प्रसिद्धो नादः तत्प्रकृतिः भागवतेऽपि पठ्यता तत्र हि समाहितात्मनो ब्रह्मन् ब्रह्मणः परमेष्ठिनः हृदाकाश हृदाकाश काशाद्भून्नाद इति प्रस्तुत्य ततो अभूत् त्रिवृदोंकार इत्युक्तम्। नादस्य तु शिव एव अर्थः। एवं त्रिशिभिः एव मात्राभिरखिलं त्रिधा अभिधाय शिवात्मानं बोधयत्यर्धमात्रे इति अथर्व इत्यादि अथर्वशिखानुसारी पुराणवचनात् सर्वथायं मन्त्रः पदस्वारस्यानुरोधात् उपक्रमाद्यनुरोधाच्च शिवविषये विषय ये कः मन्त्रः एवं ऋषिभिः यो यद्वेदादो स्वरः प्रोक्तः वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः तो कस्य उपक्रमादि अनुरोधात् च शिवविषय एव अयं मन्त्रः तत् किं रूपम् इत्याकाङ्क्षायाः शिवः किं रूपं तत्र अग्रे परदं सत्यम् इत्यादिना शिवस्य निरूपणं क्रियते जी किञ्चित् चिरजनचन्द्रिका अवलोक्यते जी संस पठ्यतां 90तमः श्लोकः तृतीयस्य तरङ्गस्य उल्लासस्य अस्ति बाह्यमिति तत्प्रथेव चेत् बाह्यमिति तत्प्रथेत चेत् तादृशप्रथनगर्भितं हि तत् तादृशप्रथनगर्भितं हि तत् अग्रे तादृशं अग्रे आगतः अग्रे अग्रिमं पठ्यताम् जी न प्रवेदयति निष्प्रमाणकं मानमं खलु साधयेत् प्रथाम् मानमं खलु साधयेत् प्रथाम् तो तत् प्राक्तने श्लोके बिम्बप्रतिबिम्बयोः तत्र नैरपेक्षेणैव बिम्बनैरपेक्षेणैव प्रतिबिम्बः प्रतिबिम्बनैरपेक्षेणैव बिम्बः तत्सर्वं भगवत्याः विमर्शात्मिकायाः किं शक्तिप्रथनं बिम्बप्रतिबिम्बरूपेण भगवती एव स्वयं स्वात्मानं विभर्ति इति मीमांसितम् आसीत् तो अस्ति बाह्यम् इति तत्प्रथेत चेत् तादृशप्रथनगर्भितं हि तत् तो अस्ति बाह्यम् इति तत्र बाह्या यथा मुकुरे मुकुरनगरे प्रतिबिम्बितं मुकुरात् बहिर्भवति मुकुरस्य अभ्यन्तरे तु न क्वापि वर्तते एवं अस्ति बाह्यमिति प्रथयेत तत्प्रथा इति चेत् तस्य प्रतिबिम्बस्य प्रथा बाह्यं भवति इति चेत् गर्भितं हि तत् तादृशप्रथनेन गर्भितम् एव भवति बिम्बः बिम्बः न प्रवेदयति निष्प्रमाणकम् अत्र किमपि प्रमाणरहितं किमपि ज्ञातुं तन्न शक्यते मानमं खलु साधयेत् प्रथाम् ये प्रथा बाह्यप्रथा भवति इत्यस्मिन् किं प्रमाणं तत्र तत्र निष्प्रमाणकं किमपि न प्रवेदयति केवलं मानम् एव प्रथां तस्य बाह्यतया तत्र तद्वत् यथा मुकुरनगरे वस्तुतः बाह्यं न भवति अभ्यन्तरेपि न भवति एवं तत्र केवलं प्रमाणमेव प्रथां ख्यातिं वस्तुत्वं साधयितुं क्षमते केवलं खलु निश्चयेन अस्य पदसंगति एवं भविष्यति अस्ति बाह्यम् इति प्रथेति चेत् तत्प्रथा बिम्बस्य प्रथा बाह्यं भवति इति चेत् तो तत् बिम्बः तादृशप्रथनगर्भितं भवति तो तत् निष्प्रमाणकं तद् न प्रवेदयति
तो मानमेव तत्प्रथां साधयेत प्रमाणेनैव तस्य प्रथां बहिरिव यत् प्रथनं भवति तत् साध्यते तेन बिम्बं विनापि सद्भावे न कापि क्षतिः इत्थं विश्वमिदं नाथे भैरवीय चिदंबरे प्रतिबिम्बमलं स्वच्छे खलु वन्य प्रसादतः भैरवीय चिदंबरे चिदाकाशे भैरवाकाशे यत् संपूर्णं विश्वं प्रतिबिंबितम् इति प्रतिबिंब्यते इति उक्त्या स्वच्छे भैरवाकाशे इदं विश्वं प्रतिबिंबितं न खलु वन्यप्रसादतः तत्र अन्यत् तस्य भैरवाकाशे प्रतिबिम्बे कस्यचित् अन्यस्य बिम्बान्तरस्य तद् प्रतिबिम्बत्वेन प्रतिबिम्बित्वम् अत्र न सुसङ्गतं खलु वन्यप्रसादतः नूनं बिम्बं विना प्रतिबिम्ब सद्भावः सद्भावे न कापेक्षति किन्तु क्व भवति एवं यत्र भैरवीय चिदंबरे स्वस्मिन् स्वात्मस्वभित्तौ कलयति धरणी मा शिवान्तं जगति पृथिव्यादि शिवभूतं जगत् यत्र प्रतिबिम्बितं स्वस्मिन् प्रतिबिम्बितं स्वात्मस्वभित्तौ प्रतिबिम्बितं तत्र बिम्ब प्रतिबिम्ब भेदः न भवति यथा साधारण प्रतिबिम्बादौ खड्ग जल इत्यादौ और प्रतिबिम्बे मुकुरादौ यथा बिम्ब प्रतिबिम्बयोर्भेदः दृश्यते तद्वत् भैरवचिदं भैरवीयचिदंबरे चिदाकाशे प्रतिबिम्ब विश्वस्य प्रतिबिम्बितस्य विश्वस्य अन्यत् कश्चित् बिम्बः न अपेक्षते यस्य तत् प्रतिबिम्बं स्यात् रोवनं हाँ जी इदानीं मात्रमानमेयरूपत्रिपुटिया अनुपालनं त्वयि नार्थक्रियां जनयति शक्तिरुत्कर्षं वर्णयन् शक्तिप्रकर्ष शक्तिरुत्कर्षं वर्णयन् शक्तिप्रकर्षवर्णनव्याजेन विनेयजनबुद्धिम् उत्तेजे विनेयः यदि यत्र कश्चित् बिम्बं विना प्रतिबिम्बं न संभवति कथमपि न संभवति तो तत्र यदि कश्चित् तर्कमात्रम् अवलम्ब्य कश्चित् विवदेत् चेत् अत एव तत्र उक्तं व्याख्यात्रेण विनेयजनबुद्धिम् उत्तेजयति ये स्तब्धाः भवन्ति केवलं ये तर्क किं वितण्डामात्रैकशरणाः ते अत्र न समाविश्यन्ते अत एव अत्र गुरुक्रमात् यदागच्छति यद्यपि युक्त्यादौ न सिद्ध्यति निरूपस्य शब्दादे कीदृशी प्रतिबिम्बता निरूप शब्दादीनामपि प्रतिबिम्बनं भवति रूपस्य प्रतिबिम्बनं भवति तत्सर्वं बिम्ब प्रतिबिम्ब इति लौकिक बिम्ब प्रतिबिम्बवत् परमेश्वर विमर्श मुकुरे यथा परमेश्वरस्य पर विमर्श मुकुरे यथा विश्व प्रपंचम प्रतिबिंब्यते तत्र लौकिकं बिम्ब प्रतिबिंब नियमः तत्र न फलितार्थ न चरितार्थ विनेयजन बुद्धिम् उत्तेजयति ये अत्र गुरुशास्त्र आगमशास्त्रे श्रद्धापिताः तेषां बुद्ध्यादौ अवताराय इदानीं ये पठ्यते इदानीं ये प्रणीयते महाकविना ईदृगे ददिति चैव माफलम् ईदृगे तदिति चैव माफलम् तत्तथेति विमर्श आन्तरः तत्तथेति विमर्शान्तरः निर्विवाद उपधान शब्दवत् निर्विवादोपधान शब्दवत् कर्मसा त्वयि पुटत्रयी स्थिता कर्मसा त्वयि पुटत्रयी स्थिता तत्र बिम्ब प्रतिबिम्बयोः बाह्य प्रथन निषेधः कथं वर्तते कर्मसा त्वयि पुटत्रयी स्थिता त्वयि एव यतोहि मात्रमानमेय इति लक्षणः किं त्रिपुटी त्वयि एव स्थिताः अत एव अत्र साधारणबिम्ब प्रतिबिम्बादिवत् बिम्ब प्रतिबिम्बयोर्भेदः अत्र नास्ति ईदृगेतदिति चैव माफलं तत्तथेत हि विमर्श आन्तरः चैव माफलं तत्र ईदृग एतत् इति यदि तुलनायाम् ईदृग एतत् ईदृग एतत् इति तस्य फलम् अत्र न भवति तत् तथा ईदृगेतत्
तत्र लक्षणादिभ्यः एतत् ईदृक् तद्घटस्तद्घटः पृथुबुदिनाकारः कपालखर्बरद्वय पृथुबुज्ञाकारः वर्तुलाकारः घटः इति ईदृगेदत् इति अत्रस्य साफल्यं नास्ति। तत्तथेति हि विमर्श अन्तरात् तत्तथा इति भवति तद्घटस्तद्घटः स्पष्टघटावभासः अस्पष्टघटावभासः भवति तथा स्पष्टघटावभासः भवति तत्तथा। तो यह तत्तथा इति प्रकृतिकः यः अन्तरः विमर्शः प्रत्यवमर्शः निर्विबाध यस्य बाधः न शक्यते निर्विबाध उपधान शब्दवत् उपधानं निर्विबाध उपधान शब्दवत् कर्मसा त्वयि कुटस्त्रेतु यथा निर्विबाध शब्दे उपधानम् उपधा भवति उपधा किं भवति उपधा ये वैयाकरणानाम् उपधा तु पृथक् भवति उपधा उपधा भवति अन्तिमस्य पूर्ववर्ती वर्णः उपधा भवति। उपधान शब्दवत् निर्विबाध उपधान शब्दवत् उपधीयते उपधानं मानम् उपधीयते अनेन इति मानम् निर्विबाधः अर्थात् निर्विबोधः इति पाठभेदः निर्विबोध उपधान शब्दवत् निर्विबोध उपधान इत्यादिवत् भगवत्यां यथा निर्विबोध उपधान इत्यादि शब्देषु यत्र निर्विबोध इति अस्मिन् बोधः वर्तते और उपधान इत्यस्मिन् उपधानम् आधानम् उपधान शब्देषु यथा अन्तर्विमर्शः भवति तथैव कर्मसा त्वयि पुटत्रयी स्थिता त्वयि पुटत्रयी मात्रमानमेयात्मकं मेयात्मिका पुटी त्रिपुटी त्वयि एव स्थिता प्रमया प्रमिति प्रमेयेण व्यवहारं निर्वाह्यं पर्यन्ते प्रमातरि सर्वं निक्षिप्य जनाः सुखमास्ते प्रमातरि सर्वं तत्र प्रमिति प्रमाण व्यवहारयोः आश्रय प्रमाता भवति इति बोधः एवं रामचंद्र महाभाग एवं आचार्य प्रमिति व्यवहारोपधायक वृत्ति विशेषः भवति प्रमाणम अस्ति एवं और तदाश्रय प्रमाता प्रमिति प्रमाणयोराश्रय प्रमाता भवति बौद्धेषु किन्तु अत्रापि प्रमिति प्रमाण व्यवहार तत्र प्रमिति प्रमाणयोर आश्रय प्रमाता प्रमाता न भवति त्रिपुटिः यतो हि भगवत्यां त्रिपुटी प्रमाण प्रमेय इति त्रिपुटी भगवत्याम् एव अवस्थिता अत एव तत्र श्रीणाम् अत्र समाहारः क्रियते सत्यमाचार्य प्रमातु पृथक् सत्ता नास्ति एव भगवती एव तद्रूपेण भासमाना इति केवलं प्रमातुः आश्रयत्वं प्रमातुः एव आश्रयत्वं स्वीक्रियते चेत् तर्हि बौद्धादीनां प्रसङ्गः अत्र उपतिष्ठेत तो श्वः अस्य वृत्तिं मध्येष्यामः ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय ओम नमः शिवाय सततम् पंचकृत्यविदायिने चिदानन्दविनस्वात्मा परमार्थावभागिने Tomorrow.